अव्यक्ताय नमः शाश्वताय नमः बुद्धिवासिने नमः सर्वसिद्धि प्रदायकाय नमः ओं भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपते देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपते देवाय नमः रुद्राय देवाय नमः मुद्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः पूजां समर्पयामि। अगरबत्ती వెలిగించామా వెలిగించి చూపించే అన్ని వెలిగించే ओम वनस्पत्यर्भवयर्थिव्यैः नानागन्धैः सहितः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृहीत आगमार्थं तु देवानां गमनार्थं तु राक्षसान् कुर्याकण्ठारवं तत्र देवताः पारुलाञ्छनं वनस्पत्यर्भवयर्थिव्यैः नानागन्धैः सहितः आग्रेय सर्वदेवानां विनायक स्वामिने नमो नमः धूपमाघ्रापयामि साध्यमेकादशंयुक्तं विनिनायोजितं प्रियं गृहाणमङ्गलं देवं त्रैलोक्यद्विरापः प्रत्यादेवं प्रयच्छामि देवाय परमात्मने त्राहि मानरकाद्घोरा दिव्यज्योतिर्नमोऽस्तुते विनायक स्वामिने नमो नमः धूपमाघ्रापयामि प्रत्यक्षं देवं गृह्णामि नैवेद्यं समर्पयामि। साम्राज्य भोगेंगे ओम साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठिनो राज्यं महाराजमाधिपत्यं अयिपुंसमुद्रपर्यन्ताया एकराडिः विशस्करं बलवन्तं प्रवर्तन्तमेव राजा गर्भगो वा संखेन्दनाय प्रपदन्नराडश्वमङ्गल्यं सततं दीर्घमायुः दशाङ्गकुकुलोपेदं सुगन्धं च सुप्रोहरं दोमं दास्यामि देवेशा ईशपुत्र नमोऽस्तुते। वरसिद्धिविनायक स्वामिने नमो नमः धूपमाघ्रापयामि देवीं वाचमजनयन् పెట్టిన ప్రసాదాలు అన్నిటి విధానం ఆవరపాలతో కలిసి నీళ్ళు చల్లి దేవుడు చూపించే స్వహం దత్సవరవరేణ్యం భగవో దేవస్య ధీమహి యో యో న ప్రచోదయాత్